स्वामी निर्मलानन्दः अद्य भगवद्गीतायाः प्रवचनं करोति, किन्तु घण्टात्मकम् अत्र उपविश्य कः शृणोति? अतः अन्ते गत्वा यत् प्रष्टव्यं तत् पृच्छामि। नमो नमः। अधुना एव प्रवचनं समाप्तं। भवती किम् इच्छति? प्रभो, अहम् अधिकं धनम् इच्छामि, आभरणानि इच्छामि, सुखम् इच्छामि। तस्य कृते कृपया मार्गदर्शनं करोतु। किमर्थम् एतानि इच्छसि? अधिकं धनम् अस्ति चेत् अधिकम् आनन्दं प्राप्नोमि। अधिकानि आभरणानि सन्ति चेत् अधिकम् आनन्दं प्राप्नोमि। अधिकं सुखम् अस्ति चेत् अधिकम् आनन्दं प्राप्नोमि। नैव, दानं करोतु, अन्येषां साहाय्यं करोतु, तस्मात् एव आनन्दं प्राप्नोति। एवम् अनुगृहीता अस्मि। एषः दानं करोतु इति उक्तवान्, किन्तु हस्तात् धनं निर्गच्छति चेत् कथम् आनन्दं प्राप्नोमि? एवं करोमि। मम प्रियसखीं लक्ष्मीं भोजनार्थम् आह्वयामि। यदा एषा लक्ष्मी आगच्छति तदा माता लक्ष्मी प्रसन्ना भूत्वा मम गृहे कनकधारां वर्षयति। भगिनी, सर्वदा सम्भाषणार्थं वा जल्पनं कर्तुं वा माम् आह्वयति। अद्य किमर्थं भोजनप्रदानाय आह्वयति? स्वामी निर्मलानन्दः दानं करोतु इति उपदिष्टवान्, अतः एव भवती भोजनार्थम् आहूतवती। यदा मम अन्नदानमाहात्म्यं भवती सर्वेभ्यः वर्णयति तदा सर्वे अपि अहमेव उत्तमा इति प्रशंसन्ति। अपि च पुनः भवती मां भोजनार्थम् आह्वयति किल, तदा आवक्काय अवलेहसहितं रुचिकरम् आन्ध्रभोजनम् आस्वादयामि। अरे, एतादृशं प्रत्युपकारार्थं वा फलमुद्दिश्य वा परिक्लिष्टं वा दानं यत् दीयते तत् राजसं दानं भवति। यदि भवती कार्यं किमपि न कर्तुम् इच्छति चेत् साक्षात् वदतु। किमर्थं नूतनान् नियमान् कथयति? नूतनान् नियमान् न भगिनी, अहं न कथयामि। साक्षात् भगवता श्रीकृष्णेन भगवद्गीतायां 17 अध्याये दानस्य विषये उक्तम्। एवं तर्हि किं करवाणि? अस्तु भोः, सर्वे तु स्वीकर्तुमेव इच्छन्ति। मत्सदृशी का दानं दातुम् इच्छति? अस्तु, आगच्छतु, परिवेशयामि। अरे, एवम् असत्कृतम् अथवा दुःखेन वा कृतं दानं तामसं दानमिति उच्यते। तथा न करणीयम्। असत्कृतम् इत्युक्ते किं वा? सत्कार्यं तु सम्यक् कृतं कार्यम्, असत्कृतं नाम सम्यक् न कृतं। दुःखेन वा अथवा निराशया वा यत् दानं क्रियते तत् सम्यक् नास्ति, तत् तामसं दानम्। एवं तर्हि दुःखं नास्ति। पश्यतु, हसन्ति आनन्देन आह्वयामि। आगच्छतु। मम गृहे अद्य पायसं, पटकं, सूपं, क्वथितं सर्वम् उष्णम् अस्ति। आगच्छतु, परिवेशयामि। अहो, अतीव बुभुक्षया किमपि न द्रष्टुं शक्नोमि। कृपया भोजनं ददातु। हे, भवान् भिक्षुकः किं? निर्गच्छ, कुत्रचित् गच्छतु। क्षणं तिष्ठ भगिनी, एषः तु बहु श्रान्तः दृश्यते। भोः, भवान् कः? मातरौ, अहं विश्वविद्यालयस्य छात्रः। गृहात्
गमनसमये कुत्रचित् मम धनस्यूतः नष्टः जातः, अतः पादाभ्यां गच्छन्नस्मि। किन्तु क्षुधा ममाक्षिणी खटखटायते। भगिनी, एतस्मै भोजनं परिवेशयतु, एषः बुभुक्षितः। हाँ, किन्तु भवत्याः कृते एव पाकं कृतम्, एतस्मै ददामि चेत् भवती किं परिवेशयामि भोः? भगिनी, मम तु बुभुक्षा एव नास्ति, एतस्य बुभुक्षा अस्ति। देशे काले पात्रे च यत् दानं दीयते तत् सात्विकं दानम् इति उच्यते, तदेव श्रेष्ठतमं दानम्। एवम्, अहं श्रेष्ठतमं सात्विकं दानम् एव कर्तुम् इच्छामि। अस्तु, आगच्छतु, उपविशतु, परिवेशयामः। आहा, रुचिकरं रुचिकरं, सम्यक् खादितम्। अन्नदाता सुखी भव। अधुना गच्छामि। पुत्रक, एकं क्षणं तिष्ठ। पादाभ्यां गच्छसि किम्? आम्, अधुना पुष्टिं प्राप्तवान्, गन्तुं शक्नोमि। किन्तु पादाभ्यां गच्छति चेत् घण्टात्मकं भवति। लोकयानस्य मूल्यं स्वीकरोतु, 10 निमेषाभ्यन्तरे प्राप्नोति, स्वीकरोतु। आहा, धन्यवादः। अहो, मम भाग्यं। सुखी भव। शिवास्ते पन्तानः। भगिनी, बहु आश्चर्यं, भवती स्वयमेव धनं दत्तवती किम्? आम्, यदा सः युवकः तृप्तः आसीत् भोजनेन, तदा अहम् अनिर्वचनीयम् आनन्दम् अनुभूतवती। अतः दानेन एव महान् सन्तोषः प्राप्तुं शक्नुमः इति सम्यक् अधुना अवगतवती। उत्तमं भगिनी, उत्तमम्। अहमपि सद्य गच्छामि। अद्य संस्कृतभारत्याः भारतीपूजा इति कार्यक्रमः अस्ति, मया तत्र गन्तव्यम्। तिष्ठतु भोः, अवशिष्टं भोजनम् अपि अस्ति किल, तत् खादावः। शीतके दोसापेषणमपि अस्ति, तदपि खादावः। अनन्तरं मिलित्वा गच्छामः। अस्तु, उत्तमविचारः भगिनी। तत्र संस्कृताय सर्वे दानं कुर्वन्ति, अहमपि तत्र किञ्चित् दानं दास्यामि। ओ, संस्कृताय दानं कुर्वन्ति, तत् सात्विकं दानम् अस्ति। अहमपि निश्चयेन संस्कृताय दानं करोमि। भवन्तः सर्वे अपि कुर्वन्ति किल? उत्तमम्। धन्यवादः। धन्यवादः।